श्री अमोघ शिवकवचम्। ॐ श्री गणेशाय नमः। ॐ अस्य श्री शिवकवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, श्री सदाशिवरुद्रो देवता, ह्रीं शक्तिः, रं कीलकं, श्रीं ह्रीं क्लीं बीजं। श्री सदाशिवप्रीत्यर्थे शिवकवचस्तोत्रजपे विनियोगः। करन्यासः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ ह्रां सर्वशक्तिधाम्ने ईशानात्मने अङ्गुष्ठाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ नं ह्रीं नित्यतृप्तिधाम्ने तत्पुरुषात्मने तर्जनीभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ मं रुं अनादिशक्तिधाम्ने अघोरात्मने मध्यमाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ श्रीं ह्रैं स्वतन्त्रशक्तिधाम्ने वामदेवात्मने अनामिकाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ वां रौं अलुप्तशक्तिधाम्ने सद्योजातात्मने कनिष्ठिकाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ यं रः अनादिशक्तिधाम्ने सर्वात्मने करतलकरपृष्ठाभ्यां नमः। अथ ध्यानम्। वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमत्युग्रं वन्दे शम्भुमुमापतिम्। ऋषभ उवाच। अथापरं सर्वपुराणगुह्यं निःशेषपापौघहरं पवित्रं जयप्रदं सर्वविपत्प्रमोचं वक्ष्यामि शैवं कवचं हितायते। नमस्कृत्य महादेवं विश्वव्यापिनमीश्वरं वक्ष्ये शिवमयं वर्म सर्वरक्षाकरं नृणां। शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकां तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तताद्यं ध्यायेत्परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धश्चरं चितानन्दनिमग्नचेतः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम्। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गम्भीरे। तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिर्भीतविश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। सकालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्च तापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रम्। कुठारवेदाङ्कुशपाशशूलकपालढक्काक्षगुणान्दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्याम्। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः त्र्यक्षश्चतुर्वक्र उरुप्रभावः सद्योऽधिजातो वस्तु मां प्रतीच्याम्। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। वेदाभ्येष्टाङ्कुशपाशटङ्क कपालढक्काक्षकशूलपाणिः सितद्युतिः पञ्चमुखोऽवतान्मामीशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्यादथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्रं सदा रक्षतु पञ्चवक्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिः द्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुर्वक्षस्थलं दक्षमखान्तकोऽव्यात्। मनोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात्कटिं धूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरोऽव्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यत् सुरवन्द्यपादः। महेश्वरः पातु दिनादियामे मां मध्ययामेऽवतु वामदेवः। त्रिलोचनः पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिःस्थितं मां। तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात्। तिष्ठतमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रथमाधिनाथः। वेदान्तवेद्योऽवतु मां निषण्णं मामव्ययः पातु शिवः शयानम्। मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकोटोपपटुप्रकोप स्फुटाट्टहासोच्चलिताण्डकोशः। घोरारिसेनरणवधुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यश्वमातङ्गघटावरूथ सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिर्ज्वलत्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहर्क्षवृकादिहिंस्रान् सन्त्रासयत्वीशधनुः पिनाकः। दुःस्वप्नदुःशकुनदुर्गतिदौरमनस्य दुर्भिक्षदुर्व्यसनदुःसहदुर्यशांसि। उत्पाततापविषभीतिमसद्ग्रहार्ति व्याधिंश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सर्वमन्त्रस्वरूपाय सर्वयन्त्राधिष्ठिताय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदूराय ब्रह्मरुद्रावतारिणे नीलकण्ठाय पार्वतीमनोहरप्रियाय सोमसूर्याग्निलोचनाय भस्मोद्धूलितविग्रहाय महामणिमुकुटधारणाय माणिक्यभूषणाय सृष्टिस्थितिप्रलयकालरौद्रावताराय। दक्षाध्वरध्वंसकाय महाकालभेदनाय मूलाधारैकनिलयाय तत्त्वातीताय गङ्गाधराय सर्वदेवाधिदेवाय षडाश्रयाय वेदान्तसाराय त्रिवर्गसाधनायानन्तकोटिब्रह्माण्डनायकायानन्त वासुकी तक्षक कर्कोटक शङ्खकुलिक पद्म महापद्मेत्यष्ट महानागकुलभूषणाय प्रणवस्वरूपाय चिदाकाशाय आकाशदिक्स्वरूपाय ग्रहनक्षत्रमालिने सकलाय कलङ्करहिताय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकसंहन्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवेदान्तपारगाय सकललोकैकवरप्रदाय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजावासाय निराभासाय निरामयाय निर्मलाय निर्लोभाय निर्मदाय निश्चिन्ताय निरहङ्काराय निरङ्कुशाय निष्कलङ्काय निर्गुणाय निष्कामाय निरुपप्लवाय निरवद्याय निरन्तराय निष्कारणाय निरन्तकाय निष्प्रपञ्चाय निस्सङ्गाय निर्द्वन्द्वाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्भयाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्तुलाय निस्संशयाय निरञ्जयाय निरुपमविभवाय नित्यशुद्धबुद्धपरिपूर्ण सच्चिदानन्दाद्वयाय परमशान्तस्वरूपाय तेजोरूपाय तेजोमयाय जय जय रुद्र महारौद्रभद्रावतार महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वाङ्ग खड्ग चर्म पाशाङ्कुश डमरु शूल चाप बाण गदा शक्ति भिन्दि पाल तोमर मुसल मुद्गर पाश परिघ भुशुण्डी शतघ्नि चक्राद्यायुध भीषण कर सहस्र मुख दंष्ट्राकराल वदन विकटाट्टहास विस्फारित ब्रह्माण्ड मण्डल नागेन्द्र कुण्डल नागेन्द्रहार नागेन्द्र वलय नागेन्द्र चर्मधर मृत्युञ्जय त्र्यम्बकपुरान्तक विश्वरूप विरूपाक्ष विश्वेश्वर वृषभवाहन विषविभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युमपमृत्युभयम् नाशय नाशय चोरभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरान् मारय मारय मम शमनुच्चाटयोच्चाटय त्रिशूलेन विदारय कुठारेण भिन्धि भिन्धि खड्गेन छिन्धि छिन्धि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणै सन्ताडय सन्ताडय रक्षांसि भीषय भीषय शेषभूतानि निद्रावय कूष्माण्डवेतालमारीच ब्रह्मराक्षसगणान् सन्त्रासय सन्त्रासय ममाभय कुरु कुरु वित्रस्तं मामाश्वासयाश्वासय नरकमहाभयान् मामुद्धर सञ्जीवय सञ्जीवय क्षुतृङ्गभ्यां मामाप्याय आप्याय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय मृत्युञ्जय त्र्यम्बक सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभ उवाच इत्येतत्कवचं शैवं वरदं व्यावृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः। शैवं कवचमुत्तमम्। न तस्य जायते क्वापि भयं शम्भोरनुग्रहात्। क्षीणायु अप्राप्तमृत्युर्वा महारोगहतोऽपि वा। सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति। सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं। यो धत्ते कवचं शैवं सदेवैरपि पूज्यते। महापातकसङ्घातैर्मुच्यते चोपपातकैः। देहान्ते मुक्तिमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं। धारयस्व मया दत्तं सद्यः श्रेयो यवाप्स्यसि। सूत उवाच। इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे। ददौ शङ्खं महारावं खड्गं चारिनिषूदनम्। पुनश्च भस्म सम्मन्त्र्य तदङ्गं परितोऽस्पृशत्। गजानां षट्सहस्रस्य द्विगुणस्य बलं ददौ। भस्मप्रभावात् सम्प्राप्त बलैश्वर्यधृतिस्मृतिः। स राजपुत्रः शुशुभे शरदर्क इव श्रिया। तमाह प्राञ्जलिं भूयः स योगी नृपनन्दनम्। एष खड्गो मया दत्तस्तपो मन्त्रानुभावितः। शितधारमिमं खड्गं यस्मै दर्शयसे स्फुटं। स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम्। अस्य शङ्खस्य निर्ह्लादं ये शृण्वन्ति तवाहिताः। ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्खाविमौ दिव्यौ परसैन्यनिवासिनौ। आत्मसैन्यस्य पक्षाणां शौर्यतेजो विवर्धनो। एतयोश्च प्रभावेण शैवेन कवचेन च। द्विषट्सहस्रनागानां बलेन महतापि च। भस्मधारणसामर्थ्याच्छत्रुसैन्यं विजेष्यसि। प्राप्य सिंहासनं पित्र्यं गोप्तासि पृथिवीमिमाम्। इति भद्रायुषं सम्यगनुशास्य समातृकम्। ताभ्यां पूजितः सोऽथ योगी स्वैर्यगतिर्ययौ। इति श्रीस्कन्दपुराणे 81सहस्र्यां तृतीये ब्रह्मोत्तरखण्डे अमोघशिवकवचं समाप्तम्। साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। ॐ।